नमो नमः। अथ श्री सूर्य अष्टोत्तर शतनाम स्तोत्रम्। ओम श्री धौम्योवाच सूर्योर्यमा भगस्तष्टा पूषार्कः सविता रविः भवस्त्रीमानुजः कालो मृत्युर्धाता प्रभाकरः पृथिव्यापश्च तेजश्च खम्बायश्च परायणं सोमो बृहस्पतिः शुक्रो बुधोऽङ्गारक एव च इन्द्रो विवस्वान् दीप्तांशो शुचिः ब्रह्मा विष्णुश्च रुद्रश्च स्कन्दो वै वरुणो यमः वैद्युतो जाठरैश्चाग्निरैन्धनस्तेजसां पतिः धर्मध्वजो वेदकर्ता वेदाङ्गो वेदवाहनः कृतन्त्रेताद्वापरश्च कलिः सर्वबलाश्रयः कलाकाष्ठामूर्ताश्च छपायामस्तथाक्षणः संवत्सरकरो श्रद्धा कालचक्रो विभावसु पुरुषशाश्वतो योगी व्यक्ताव्यक्तः सनातनः कालाध्यक्ष प्रजाध्यक्षो विश्वकर्मा तमोनुतः वरुणस्सागरो अंशुश्च जीवूलो जीवनोरिह भूताश्रयो भूतपतिर्सर्वलोकनमस्कृतः सृष्टा संवर्तको वह्निः सर्वस्याधिर्लोलुपः अनन्तः कपिलो भानो कामदः सर्वतोमुखः जयो विशालो वरदः सर्वधातुविशेषिता मनस्सुपर्णो भूतादि श्रीगृगः प्राणधारकः धन्वन्तरी धूमकेतुरादिदेवो तुते सुतः द्वादशात्मरविन्दाक्षा पितामाता पितामहः स्वर्गद्वारं प्रजाद्वारं मोक्षद्वारं दृष्टपम् देहकर्ता प्रसन्नात्मा विश्वात्मा विश्वतोमुखः चराचरात्मा सूक्ष्मात्मा मैत्रेयः करुणान्वितः एतद्वै कीर्तनीयस्य सूर्यस्यामृततेजसः नामाष्टशतकं चेदं प्रोक्तमेतत् स्वयंभुवा। ओम